इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। राष्ट्रपतिः द्रौपदी मुर्मुः अल्जीरिया, मॉरिटानिया, मलावी इत्येतेषां देशानां यात्रायाः अनन्तरं नवदिल्लीं प्रति प्रस्थिता। उपराष्ट्रपतिना श्रीजगदीप धनखड़ेन शिक्षायाः व्यावसायीकरणत्वात् शिक्षा प्रभाविता भवन्ती अस्तीति प्रतिपादितम्। केन्द्रीय वित्तमन्त्रिणा निर्मला सीतारामन् इत्यनया प्रोक्तं यत् मैक्सिको भारतयोः संयुक्तप्रयासैः अत्युन्नत वैद्युतिक उपकरणादिषु विविधीकरणद्वारा सुकरा स्थितिः इतोऽपि सुदृढा भवितुमर्हतीति। 24,200 शरसन्धान विश्वचषक स्पर्धायाः निर्णायक प्रतियोगिता अद्य मैक्सिको देशे आरभ्यते। अपि च भारतीय ऋतुविज्ञान विभागेन अग्रिमयोः दिनद्वयतः दिनत्रयं यावत् तमिलनाडु, पुदुच्चेरी, कर्णाटक सहित राष्ट्रस्य दक्षिणभागेषु धारासारवर्षायाः सम्भावना प्रकटितास्ति। अथ वार्ताः विस्तरेण। राष्ट्रपतिः द्रौपदी मुर्मुः अल्जीरिया, मॉरिटानिया, मलावी इत्येतेषां देशानां यात्रायाः अनन्तरं नवदिल्लीं प्रति प्रस्थिता। अस्मद्वार्ताहरेण प्रोक्तं यत् राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः सोत्साहं पारम्परिकरीत्या च निर्गमन समारोहः समायोजितः। मलावी देशस्य उपराष्ट्रपतिना माइकल बिज्विक इत्यनेन अन्यैश्च अधिकारिभिः तस्यै यात्रावसानोत्सर्गः दत्तः। राष्ट्रपतिना अनया यात्रया अफ्रीकी देशैः सह भारतस्य सम्बन्धेषु एकः नवीनोऽध्यायः योजितोऽस्ति। उपराष्ट्रपतिना श्रीजगदीप धनखड़ेन शिक्षायाः व्यावसायीकरणत्वात् शिक्षा प्रभाविता भवन्ती अस्तीति प्रतिपादितम्। श्रीधनखड़ः अद्य मध्याह्ने सीकर जनपदस्य एकस्मिन् अशासकीय शिक्षणसंस्थाने भाषमाणः अवोचत् यत् शिक्षायाः व्यावसायीकरणं राष्ट्रस्य भविष्याय कदापि स्वस्तिकरं नास्तीति। तेनोक्तं यत् शिक्षा कदापि आयस्य साधनं नासीत्, अपितु त्यागस्य, दानस्य, स्वस्थसमाजस्य निर्माण हेतुश्च आसीत्। श्रीधनखड़ेन प्रोक्तं यत् सम्प्रति शिक्षा तादृशं वस्तुभूतमस्ति यस्य विक्रयणं लाभाय क्रियते, येन हि शिक्षायाः गुणवत्तायां प्रतिकूलप्रभावाः जायमानाः सन्ति। उपराष्ट्रपतिना प्रोक्तं यत् अनुसन्धान नवाचाराणां सर्वातिबृहत्तमाः लाभार्थिनः उद्योगाः वर्तन्ते, ये हि राष्ट्राय विश्वपटले शक्तिं यच्छन्ति। श्रीधनखड़ः उक्तवान् यत् वैदेशिक आक्रमणकारिणः प्राचीनभारतस्य ज्ञानकेन्द्राणि नष्टीकृतवन्तः। ब्रिटिश शासनकाले च भारतीय शिक्षण संस्थानानि समापितानि। तेनोक्तं यत् छात्राः सम्प्रति शिक्षायै विदेशं जिगमिषन्ति, परन्तु भारते एतदर्थम् अनेके अवसराः सन्ति। उपराष्ट्रपतिना राष्ट्रिय शिक्षा नीतेः प्रशंसां कुर्वन् एतां क्रान्तिकरः पदक्षेपो अस्तीत्यपि उक्तम्। केन्द्रीय वित्तमन्त्रिणा निर्मला सीतारामन् इत्यनया प्रोक्तं यत् मैक्सिको भारतयोः संयुक्तप्रयासैः विशेषतः सेमीकण्डक्टर, प्रिंटेड सर्किट फलक सहित अन्येषु अत्युन्नत वैद्युतिक उपकरणादिषु विविधीकरणद्वारा सुकरा स्थितिः इतोऽपि सुदृढा भवितुमर्हतीति। वित्तमन्त्रिणा मैक्सिको सिटीति क्षेत्रे व्यापार विनिवेशयोः सहयोगाभिवर्धयितुं भारत मैक्सिको व्यापार विनिवेश शिखर सम्मेलने भागं भजन्त्या एतदुक्तम्। सम्मेलनेऽस्मिन् मैक्सिको सिटी इत्यस्य आर्थिक विकास मन्त्री मनोला जबोल्जा अल्दामा इत्येषोऽपि शिखर सम्मेलनेऽस्मिन् प्रातिभाग्यम् अकरोत्। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति।
रक्षामन्त्रिणा राजनाथ सिंहेन उक्तं यत् अत्याधुनिक प्रविधिषु विनिवेशं कृत्वा अपि चैकस्य सुदृढ रक्षा पारिस्थितिकीय तन्त्रस्य पोषणं कृत्वा प्रशासनेन सुनिश्चितमस्ति यत् सशस्त्रबलानि भविष्यत्कालाय सन्नद्धानि स्युरिति। अद्य नवदिल्ल्यां राष्ट्रिय रक्षा महाविद्यालयस्य विशिष्टाचार्यछात्राणां 62तमं दीक्षान्त समारोहं सम्बोधयन् श्रीसिंहः अकथयत् यत् साम्प्रतिके काले युद्धभूमिः सागरीय वायव्यादि पारम्परिक क्षेत्राणि अतिरिच्य बहिर्निर्गतास्ति। श्रीसिंहेनोक्तं यत् सशस्त्रबलानि सम्प्रति बहुक्षेत्रीय वातावरणेषु कार्याणि सम्पादयन्ति। Artificial intelligence or AI have the potential to revolutionize military operations from predictive analytics to autonomous decision-making systems. You will be the leaders who will have to decide where and how to leverage this technology and whether you will deploy this technology to enhance situational awareness or to optimize resource allocation or to improve decision-making in real time. रक्षामन्त्री अवदत् यत् अद्यतनीये पारस्परिकतया सम्बद्धे संसारे सैन्यनेतृभ्यः आवश्यकमस्ति यत् भूराजनीतिम् अन्ताराष्ट्रिय सम्बन्धान् वैश्विक सुरक्षा संघटनानि च ते सम्यक्तया विजानीयुरिति। जम्मूकश्मीरेति केन्द्रशासित प्रदेशे उपराज्यपालेन मनोज सिन्हा वर्येण श्रीनगरस्य ईदगाहेति निर्वाचनक्षेत्रात् विधानसभा निर्वाचने विजिताय वरिष्ठाय नेशनल कॉन्फ्रेंस दलस्य नेत्रे मुबारक गुल इत्यस्मै कार्यकारी विधानसभा अध्यक्षत्वेन पदस्य गोपनीयतायाश्च शपथग्रहणं कारितम्। अद्य श्रीनगरस्य राजभवने एकस्मिन् समारोहे तस्य शपथग्रहणं जातम्। अस्मिन् अवसरे मुख्यमन्त्री उमर अब्दुल्ला, उपमुख्यमन्त्री सुरेन्दर चौधरी, सकीना याटू, जावेद डारह, जावेद राणा, सतीश शर्मा इत्यादयः मन्त्रिमण्डलीय सदस्याः अपि उपस्थिताः आसन्। श्री गुलः शुक्रवासरे जम्मूकश्मीर विधानसभायाः सभापतित्वेन नियुक्तः। सः श्वः जम्मूकश्मीर विधानसभायाः नवनिर्वाचितेभ्यः सदस्येभ्यः शपथग्रहणं कारयिष्यति। आगामी झारखण्ड विधानसभा निर्वाचनाय INDIA इत्यनेन घटबन्धनेन आसन्दानां विभजनं सुनिश्चितम्। झारखण्ड मुक्ति मोर्चा इति दलेन सह कांग्रेसश्च 70 आसनेषु प्रतिस्पर्धां करिष्यतः। रांचीनगरे वार्ताहरान् सम्बोधयन् झामुमो दलस्य कार्यकारी अध्यक्षः हेमन्त सोरेनः उक्तवान् यत् राजद माकपा माले दलेभ्यः 11 आसनानि दत्तानि। श्री सोरेनः अवदत् यत् झामुमो कांग्रेसयोः मध्ये आसनानां विभाजने शीघ्रमेव निर्णयः भविष्यति। हेमन्त सोरेन उक्तवान् यत् अभ्यर्थीनां सूचिः अपि सज्जा अस्ति, शीघ्रमेव प्रसारिता भविष्यतीति। भारतीय ऋतुविज्ञान विभागेन अग्रिमयोः दिनद्वयतः दिनत्रयं यावत् तमिलनाडु, पुदुच्चेरी, कर्णाटक सहित राष्ट्रस्य दक्षिणभागेषु धारासारवर्षायाः सम्भावना प्रकटितास्ति। विभागेन सोमवासरान्तं यावत् अंडमान निकोबार द्वीप समूहेष्वपि एतादृशी एव स्थितिः भविष्यतीति भविष्यवाणी कृतास्ति। 24,2000 शरसन्धान विश्वचषक स्पर्धायाः निर्णायक प्रतियोगितायाम् अद्य मेक्सिको देशे क्रीड्यते। प्रतियोगितायां रिकर्व तथा कंपाउंड इवेंट इत्यत्र व्यक्तिगत पुरुष महिला स्पर्धाः भविष्यन्ति। 5 भारतीय धनुर्धराश्च देशस्य प्रातिनिध्यं करिष्यन्ति। न्यूजीलैंड भारतयोः मध्ये क्रीड्यमानायां क्रिकेट निकष स्पर्धायाम् अद्य चतुर्थदिवसस्य क्रीडायाः समाप्तौ बेंगलुरु नगरे भारतीय दलेन 62,400 धावनाङ्कान् विरच्य 7,अधिकैक धावनाङ्कानां लक्ष्यं प्रदत्तम्, यत्र सरफराज खानस्य 1,100 धावनाङ्कानां क्रीडया सह 99 धावनाङ्काश्च ऋषभ पन्तेन अर्जिताः। क्रीडैषा वर्षा बाधिता आसीत् इति वार्ताः।